श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं अष्टाविंशः सर्गः सारणोक्तावशिष्टं शुकः कथयति। सारणस्य वचः श्रुत्वा रावणं राक्षसाधिपं बलमादिश्य सत्सर्वं शुको वाक्यमथाब्रवीत्। अस्थितान् पश्यसि यानेतान् मत्तानिव महाद्वीपान् न्यग्रोधानिव गाङ्गेयान् सालान् हैमवतानिव। एते दुष्प्रसहा राजन् बलिनः कामरूपिणः दैत्यदानवसङ्काशा युद्धे देव पराक्रमाः। येषां कोटिसहस्राणि नव पञ्च च सप्त च तथा शङ्कुसहस्राणि तथा वृन्दशतानि च। एते सुग्रीवसचिवा किष्किन्धानिलया सदा हरयो देवगन्धर्वैरुत्पन्नाः कामरूपिणः। यौ यौ पश्यसि तिष्ठन्तौ समानौ देवरूपिणौ मैन्दश्च द्विविदश्चैव ताभ्यां नास्ति समो युधि। ब्रह्मणा समनुज्ञाता अमृतप्रशिनावुभौ आशंसेते यथा लङ्कामेतौ मर्दितुमोजसा। यं तु पश्यति तिष्ठन्तं प्रभिन्नमिव कुञ्जरं यो बलात् क्षोभयेत् क्रुद्धः समुद्रमपि वानरः। येषोऽभिगन्तालङ्कायां वैदेह्यास्तव च प्रभो एनं पश्य पुरा दृष्टं वानरं पुनरागतं ज्येष्ठकेसरिणः पुत्रो वातात्मज इति श्रुतः हनुमानिति विख्यातो लङ्घितो येन सागरः। कामरूपो हरिश्रेष्ठो बलरूपसमन्वितः अनिवार्य गतिश्चैव यथा सततगः प्रभुः। अद्यन्तं भास्करं दृष्ट्वा बालः किल बुभुक्षितः। त्रयो जनसहस्रं तु अध्वानमवतीर्य हि आदित्यमाहरिष्यामि न मे क्षुत्प्रतियास्यति इति निश्चित्य मनसा पुप्लुवे बलदर्पितः। अनादृष्टवतं देपिति देवर्षिराक्षसैः अनासाध्यैव पतितो भास्करोदयने गिरो। पतितस्य कपेरस्य हनुरेका शिलातले किञ्चित् भिन्ना दृढहनुर्हनुमानेश तेन वै सत्यमागमयोगेन ममैव विदितो हरिः। नास्य शक्यं बलं रूपं प्रभावो वानुभाषितुम् एष आशंसते लङ्कामेका मतिप्तुमोजसा येना जाम्बव जाज्वलज्यते सौ धूमकेतुस्तवाद्य वै लङ्कायां निहितश्चापि कथं विस्मरसे कपिं। यस्यैषानन्तरशूरः श्यामः पद्मनिभेक्षणः इक्ष्वाकूनम् अतिरयतो लोके विश्रुतपौरुषः। यस्मिन्न चलते धर्मो यो धर्मं नाति वर्तते यो ब्राह्ममस्त्रं देशां वेदां वेषां च वेदवेदविदां वरः। यो बिन्द्याद् गगनम् मेदिनीं वापि धारयेत् यस्य मृत्योरिव क्रोधः शक्रस्येव पराक्रमः। यस्य भार्या जनस्थानात् सीता चापि हृता त्वया स एष रामस्त्वां राजन् योद्धुं समभिवर्तते। यस्यैष दक्षिणे पार्श्वे शुद्धजाम्बून प्रभः विशालवक्षास्तां राक्षो नीलकुञ्चितमूर्धजः। एषो हि लक्ष्मणो नाम भ्रातुः प्रियहिते रतः नये युद्धे च कुशलः सर्वशस्त्रभृतां वरः।
अमर्षीम अमर्षीम दुर्जये दुर्जयो जेता विक्रांतस्य जयी बलि रामस्य दक्षिणो बाहुर्नित्यं प्राणो बहिश्चरः नह्येष राघवस्यार्ते जीवितं परिरक्षति एषैव शंसते युद्धे निहन्तुं सर्वराक्षसान् यस्य सत्यमसौ पक्षं रामस्याश्रित्य तिष्ठति रक्षो गणपरिक्षिप्तो राजा ह्येष विभीषणः श्रीमता राजराजेन लङ्कायामभिषेचितः त्वामसौ प्रतिसंरब्धो युद्धायैषो यैषो विवर्तते यं तु पश्यसि तिष्ठन्तं मध्ये गिरिमिवाचलं सर्वशाखामृगेन्द्राणां भर्तारममितौजसं तेजसा यशसा बुद्ध्या बलेनाभिजनेन च यः कपीनति बभ्राज हिमवानिव पर्वतः किष्किन्धाम्यः समद्यास्ते दुर्गां सगहन द्रुमां दुर्गां पर्वत दुर्गम्यां प्रधानैः सह यूतपैः यस्यैषा काञ्चनी माला शोभते शतमु पुष्करा कान्ता देवमनुष्याणां यस्यां लक्ष्मी प्रतिष्ठिता एतां मालां च तारां च कपिराज्यं च शाश्वतं सुग्रीवो वालिनं हत्वा रामेण प्रतिपादितः शतं शतसहस्राणां कोटिमाहुर्मनीषिणः शतं कोटिसहस्राणां शाङ्कुरित्य अभिधीयते शतं शाङ्कुसहस्राणां महाशङ्कुरिति स्मृतः महाशङ्कुसहस्राणां शतं वृन्दमिहोच्यते शतं वृन्दसहस्राणां महावृन्दमिति स्मृतं महावृन्दसहस्राणां शतं पद्मिः होच्यते शतं पद्मसहस्राणां महापद्ममिति स्मृतं महापद्मसहस्राणां शतं सर्वमिहोच्यते शतं कर्वसहस्राणां महाकर्वमिति स्मृतं महाकर्वसहस्राणां समुद्रमभिधीयते शतं समुद्रसहस्रं बहौगमिति विश्रुतं शतमोघसहस्राणां मघौघ इति विश्रुतः एवं कोटिसहस्रेण शङ्कूनां च शतेन च महाशङ्कुसहस्रेण तथा वृन्दशतेन च महावृन्दसहस्रेण तथा पद्मशतेन च महापद्मसहस्रेण तथा खर्वशतेन च समुद्रेण च तेनैव महौघेन तथैव च एष कोटिमहौघेन समुद्रसदृशेण च विभीषणेन वीरेण सचिवै परिवारितः सुग्रीवो वानरेन्द्रस्त्वां युद्धार्थम् मनुवर्तते महाबलवृतो नित्यं महाबलपराक्रमः इमां महाराज समीक्ष्य वाहिनीमुपस्थितां प्रज्वलित ग्रहोपमां ततः प्रयत्नः प्रमरमो विधीयतां यथा जयस्यान्न परैः परार्भवः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे अष्टाविंशः सर्गः।